ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं धन्वन्तरिं भगवन् षोडशाक्षरं
समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं। धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं। धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं। धन्वन्तरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तु ते। ॐ श्री कुबेराय यक्षराजा नमस्तुभ्यं। धन्वन्तरिं भगवन् षोडशाक्षरं